श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ प्रथमोऽध्यायः। நான்காவது ஸ்கந்தம் முதலாவது அத்தியாயம். ஸ்வாயம்புவ மனுவினது பெண்களின் வம்ச வர்ணனை. மைத்ரேய உவாச்ச மனோஸ்து சதரூபாயாம் திஸ்ரः கன்யாश्च ஜக்ஞிரே आहूतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः। आहूतिं रुचये भ्रातादभिभ्रातृमतीं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेन समाधिना यस्तयोः पुरुषः साक्षात् विष्णुर्यज्ञस्वरूपदृक् या स्त्री सा दक्षिणा भूतेः अंशभूतानपायिनी आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणाम् तां कामयानां भगवानुवाह यजुषां पतिः तुष्टायां तोषमापन्नो अजनयत् द्वादशात्मजान् तोषः प्रतोषसन्दोषो भद्रशान्तिरडस्पतिः इत्मः कविर्विभुस्वग्नः सुदेवो रोचनोद्विषट् दूषितानाम ते देवा आसन् स्वायम्भुवान्दरे मरीचिमिश्रा ऋषयो यज्ञसुरगणेश्वरः प्रियव्रतः उत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्तॄणामनुवृत्तं तदन्तरं देवहूतिं मदात्ताद कर्दमायात्मजां मनुः तत्सम्बन्धिश्रुतप्रायं भवता गततो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छत्यत्कृतः सर्गस्त्रिलोक्यां विततो महान् याः कर्दमसुताः प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे पत्नी मरीचेस्तु कला सुषवे कर्दमात्मजा कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमासूतविरजं विश्वगं च परन्तप देवकुल्यां हरे पादशौचात्याभूत्सरिद्दिवः अत्रे पत्न्यनसूयात्रीं जज्ञे शूयसशस्सुतान् दत्तं दुर्वाससं सोमम् आत्मेश ब्रह्मसम्भवान् विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठाः स्थित्युत्पत्यन्त हेतवः किञ्चिच्चिकीर्षवो जाता एतदाख्याहि मे गुरो मैत्रेय उवाच ब्रह्मणानोदितसृष्टौ अद्रिर्ब्रह्मविदां वरः सह पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तबक पलाशाशोककानने वार्भिस्रवद्भिरुद्गुष्टे निर्विन्द्यायासमं ततः प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठदेगपादेन निर्द्वन्द्वो नीलभोजनः शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामैदसाग्निना निर्गतेन मुनेर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः
अप्सरो मुनिगन्धर्वसिद्धविद्यातरोरगैः वितायमान यशसस्तदाश्रमपदं ययुः तद्भ्रातुर्भावसंयोगविद्योतितमना मुनिः उत्तिष्ठन्नेकपादेन ददर्श विभुदर्शभान् प्रणम्य दण्डवद्भूमौ उपतस्तेऽर्हणाञ्जलिः वृषहंससुपर्णस्थान् स्वैश्चिह्नैश्च चिह्नितान् कृपावलोकेन हसद्वदनेनोपलम्बितान् तद्रोचिषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवणं युञ्जनस्तावीत् संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्मविष्णुगिरिशाः प्रणतोऽस्म्यहं वः तेभ्यः क एव भवतां मह्यो बहूतः एको मयेह भगवान् विबुधप्रधानश्चित्तीकृतः प्रजननाय कथं नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि धूराद्भूतप्रसीदत महामिह विस्मयो मे मैत्रेय उवाच इति तस्य वच श्रुत्वा त्रस्यते विभुदर्शभाः प्रत्याहुश्लक्ष्णया वाचा प्रहस्यतमृषिं प्रभो देवाऊचुः यथा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वैध्यायति ते वयम् अतास्मदंशभूतास्ते आत्मजा लोकविश्रुताः भवितारोङ्गभद्रं ते विस्रप्स्यन्ति च ते यशः एवं कामवरं दत्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयोः सम्यक् दम्भद्योर्मिषतोस्ततः सोमो भूद्ब्रह्मणोंशेन दत्तो विष्णोस्तु योगवेत् दुर्वासा शङ्करश्यांसो निबोधाङ्गिरसः प्रजाः श्रद्धा त्वङ्गिरसः पत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तता तत्पुत्रावपरावास्तां ख्यातौ स्वारोचिषेन्तरे उतत्यो भगवान् साक्षात् ब्रह्मिष्ठश्च बृहस्पतिः पुलस्त्यो जनयत्पत्न्यामगस्त्यं च हविर्भुवि सोऽन्यजन्मनि दह्राग्निर्विश्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्तु इडविडासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रीणसूतसतीसुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रतोरपि क्रिया भार्या वालखिल्यानसूयत ऋषीन् षष्टिसहस्राणि ज्वलतो ब्रह्मतेजसा ऊर्जायां जज्ञिरे पुत्रा वसिष्ठस्य परं तप चित्रकेतुप्रधानास्ते सप्त ब्रह्मर्षयो मलाः चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बनो वसुभृत्यानो द्युमान् शक्त्यादयो परे
सिद्धिस्तु अदर्वणः पत्नी लेभे पुत्रं धृतव्रतं दद्यञ्चम् अश्वशिरसं भृगोर्वंशं निबोध मे। भृगुख्यात्या महाभागः पत्न्यां पुत्रान् अजीजनत् दातारं च विदातारं श्रियं च भगवत्पराम् आयतीं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यां दयोरभवतां मृकण्डः प्राण एव च मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरामुनिः कविश्च भार्गवो यस्य भगवानुशनासुतः तयेते मुनयः क्षत्तर्लोकान् सर्गैरभावयन् एष कर्दमदौहित्रसन्तानः कथितस्तव शृण्वतः श्रद्दधानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दक्ष उपयेमे ह्यजात्मजः तस्यां ससर्ज दुहितृः षोडशामललोचनाः त्रयोदशाधातर्माय ततैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवचिदे श्रद्धा मैत्री दया शान्तिस्तुष्टिः पुष्टिः क्रियोन्नतिः बुद्धिर्मेधा ह्रीर्मूर्तिर्धर्मस्य पत्न्यः श्रद्धा सूतशुभं मैत्री प्रसादमभयं दया शान्तिः शुकं मुदं तुष्टिः स्मयं पुष्टिरसूयत योगं क्रियोन्नतिर्दर्भम् अर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षा तु क्षेमं ह्रीप्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिर्नरनारायणावृषि ययोर्जन्मन्यदो विश्वम् अभ्यनन्दत्सु निर्वृतं मनांसि कगुभो वाताः प्रसेदुः सरितोद्रयः दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ते स्म स्त्रियो देव्य आसीत् परममङ्गलं देवा ब्रह्मादयः सर्वे उपतस्तुरभिष्टवैः देवाऊचुः यो मायया विरचितं निजयात्मनीदं के रूपभेदमिव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणाननुमेय तत्त्वः दृश्याददप्रकरुणेन विलोकनेन यश्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतौ लब्धावलोकैर्ययुतुरर्चितौ गन्धमादनं ताविमौ वै भगवतो हरेरंशाविहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरुद्वहौ स्वाहाभिमानिनश्चाग्नेरात्मजान् स्त्रीन् अजीजनत् पावकं पवमानं च शुचिं च हुतभोजनं तेभ्योऽग्नयः समभवन् चत्वारिंश्च पञ्च च त एवैकोनपञ्चाशत् शाकं पितृपितामहैः वैतानिके कर्मणि यत् नामभिर्ब्रह्मवादिभिः
आग्नेय इष्टयो यज्ञे निरूप्यन्ते अग्नयस्तु ते अग्निष्वाता बर्हिषतः सोम्याः पितर आज्यपाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो दधार कण्ये द्वे वयूनां धारिणीं स्वदा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवं देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्यप्रतिरूपे स्वे भवाया नागसेरुषा अप्रौढैवात्मनात्मानम् अजहात् योगसंयुता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्रथमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।